विजाहि शत्रून् अमित्रः वृत्रः रस्युः च विश्वावसोऽन्यभारात्वं नः त्वमिमन्यो अविवोद्योजा स्वयंभोर्भावो अभिमादिशाः विश्वजर्षणिः सहोरिः सह वानस्मात् सोऽजप्रदानासु देहि अभागः सन्नपरेदो अस्मितवक्रत्वादविषस्य प्रचेतः तन्त्वामन्यो क्रतुर्जीढाहं स्वातनोर्बलदेयाय मेहि अयन्ते अस्यो मे भगवान् प्रादीचीनः साहुरे विश्वदायः मन्यो वज्जन्न भीमामावृत्साना वदस्यो ऋतपोऽध्यापे अभिप्रेहि दक्षिणदो भावामेधा रुद्राणि जङ्गना बभूरि द्योमेते धरुणं मध्वो अग्रभुवावो भांश प्रथमापि भाव त्वया मन्यो सरथमारुजन्तो हर्षमाणासो दुहितामारुत्रः दिग्मे च वायोदासं दिशानाभिप्रयम् अग्निरोपाः अग्निदेवमन्यो त्रिविधस्रास्तदेनानेन सौरे भूतयेति हत्वा यजत्रो विभाजस्व मेधवो जो विमानो विबुधो नुदस्व सहस्रमन्यो अभिमातिमस्मे रुजन्मणं प्राणुरन् प्रेहि शत्रून् उग्रं देवाजो नन्वाजो रत्रेव शिवशं नयस एकशत्वम् एको वज्रताय गतो